ವೀಕ್ಷಕರಿಗೆ ನಮಸ್ಕಾರಗಳು ವೀಕ್ಷಕರೇ ಇವತ್ತಿನ ದಿವಸ ನಾವು ಈ ನವರಾತ್ರಿಯ ನಿಮಿತ್ತವಾಗಿ ವಿಶೇಷವಾಗಿ ಈ ದುರ್ಗಾ ಕವಚ ಸ್ತೋತ್ರವನ್ನು ನಾನಿವತ್ತು ಹೇಳ್ತಾ ಇದ್ದೇನೆ ಇದು ಅತ್ಯಂತ ಮಹತ್ವದ ಸ್ತೋತ್ರವಾಗಿದ್ದು ಕವಚ ಅಂತಂದರೆ ನಮ್ಮನ್ನು ಎಲ್ಲ ರೀತಿಯಿಂದ ಸಂರಕ್ಷಣೆ ಮಾಡುವಂಥ ಮಂತ್ರಭಾಗ ಇದರಿಂದ ವಿಶೇಷವಾಗಿ ನಮ್ಮಲ್ಲಿ ಆರೋಗ್ಯ ವೃದ್ಧಿ ಎಲ್ಲ ರೀತಿಯ ಸಂಪತ್ತು ಮತ್ತು ವಿಶೇಷವಾಗಿ ಶತ್ರುಗಳ ಉಚ್ಚಾಟನೆಗೆ ಇದನ್ನು ನಾವು ಪ್ರತಿನಿತ್ಯ ಅದರಲ್ಲೂ ವಿಶೇಷವಾಗಿ ನವರಾತ್ರಿಯಲ್ಲಿ ಸಾಯಂಕಾಲದ ಸಮಯಕ್ಕೆ ಕೇಳತಕ್ಕದ್ದು ಇದರಿಂದ ಬಹಳ ಎಲ್ಲ ರೀತಿಯ ದೋಷಗಳು ಪೂರ್ಣವಾಗಿ ನಿಮಗೆ ಖಂಡಿತವಾಗಿಯೂ ಆ ದೇವಿಯ ಪ್ರಸಾದದ ಅನುಗ್ರಹ ಆಗುತ್ತೆ ಇದನ್ನು ದಯವಿಟ್ಟು ಎಲ್ಲರೂ ಶ್ರವಣವನ್ನು ಮಾಡತಕ್ಕದ್ದು ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ ಹರಿ ಓಂ श्रीगणेशाय नमः श्रीसरस्वत्यै नमः श्रीगुरुभ्यो नमः श्रीकुलदेवतायै नमः ॐ अभिघ्नमस्तु ॐ नारायणाय नमः ॐ नराय नमः ॐ सरस्वतीदेव्यै नमः ॐ वेदव्यासाय नमः ॐ अस्य श्रीचीकवचस्य ब्रह्मा ऋषिः अनुष्टुप्छन्दः चामुण्डादेवता अङ्गन्यासूक्तमातरो बीजम् दिग्बन्धदेवतास्तत्त्वम् श्रीजगदम्बाप्रीत्यरथे सप्तशतीपाठाङ्गजपे विनियोगः ॐ नमश्चण्डिकायै ॐ मार्कण्डेयमुवाच ॐ परं लोके सर्वरक्षाकरन्नृणाम् यन्न कस्यचिदाख्यातं तन्मे ब्रूहि पितामह ब्रह्म उवाच अस्ति गुह्यतमं विप्रसर्वभूतोपकारकम् देव्यास्तु कवचमपुण्यमतच्छृणुष्व महामुने प्रथमं शैलपुत्रीति द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकम् पञ्चमम् अस्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रिश्च महागौरीति चाष्टमम् नवम्म सिद्धिदात्री च नव दुर्गा प्रकीर्तिताण महात्मना अग्निना दह्यमस्तु शत्रुमध्ये गणे विषमे दुर्ग चयार्ता शरण गता नेशाजाते किंचिदशुम रणसंगटे नाप तस् पश्या शोकदुख भे यैस्तु भक्त्या स्मृता नूनं तेषां सिद्धिप्रजायते प्रेतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्रिगजसमारूढ वैष्णवी गरुडासना कौमारी शिखिवाहना ब्राह्मी हंससमारूढ सर्वाभरणभूषिता नानाभरणशोभाढ्यनारत्नोपशोभिताः दृश्यन्ते रथमारूढा देव्यः क्रोधसमाकुलाः शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं खेटकम् अतोमरञ्चैव परशुम्बाशमेव च कुन्तायुधं त्रिशूलं च शार्ङ्गमायुधमुत्तमम् दैत्यानां देहनाशाय दे भक्तानाम् अभयाय च धारयन्त्यायुधानीत्थं देवानां च हिताय वै महाबले महोत्साहे महा त्राहि त्राहिमां देवि दुष्प्रेक्षे शत्रूणां भयवर्धिने प्राच्यां रक्षतु मामैन्द्रि आग्नेयामग्निदेवता दक्षिणेवत वाराही नैरृत्यां खड्गधारिणी प्रतीच्याम वारुणी रक्षे द्वायव्याममृगवाहिनी उदीच्यां रक्षकौबेरि ईशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेदधस्ताद्वैष्णवी तथा एवं दशदिशो रक्षेच्चामुण्डा शववाहना जया मे अग्रतस्थातु विजयास्थातु पृष्ठतः अजिता वामपार्श्वे तु दक्षिणे चापराजिता शिखां मे द्योतिनी रक्षे मामूर्ध्नि व्यवस्थिता मालाधरीललाटे च भ्रुवौ रक्षेद्यशस्विनी त्रिनेत्रा त्रिनेवो्येय यम यमघंटा च नासी के शखिनी चक्षुषोध्ये श्रोत्रोर्द्वार कपोलौ का कालिका रक्षेकर्णमूले नासिकायां सुगंधा च उत्तरोष्ठे उत्तरों चर्चि अधरे चामृतकलाजिवायांज सरस्वती दंतानक्षतकौम कंठमध्ये तो चंडिका घंटि का चिघंटा च महाम चालुके काम रक्षे दवाचं मे सर्वंग ग्रीवायां भद्रकांशे धनुर्धरी नीलग्रीवा बहिकंठे नलिका नलकूबरी खड्गधारिण्युभ स्कंधौ बाहू मे वज्रधारिणी रक्षे दंबिका चांगुीस्तथा नखाच्छूलेश्वरी रक्षेत् कुक्षौ रक्षेन्नलेश्वरी स्तनौ रक्षेन्महालक्ष्मीरमनश्शोकविनाशिनी हृदयं ललिता देवी शूलधारिणी नाभौ च कामिनी रक्षेद्गुह्यं गुह्येश्वरी तथा कट्याम्भगवती रक्षेज्जानुनि विन्ध्यवासिनि भूतनाछ नाथा च मेढम्ये ऊरू महिषवाहिनी जङ्घे महाबला प्रोक्ता सर्वकामप्रदायिनी गुल्फयोर्नारसिंहे च पादौ चामिततेजसी पादाङ्गुलिः श्रीर्मे रक्षयित्पादाधस्तलवासिनी नखान्दंष्ट्राः करालीशकेचांश्चैवोर्ध्वकेशिनी रोमकूपेषु कौबेरी त्वचं वागीश्वरी तथा रक्तमज्जावसा पार्वती अंत्रणि कालरात्रिश्च मुकुटेश्वरी पद्वती पद्नकोषे कफे चूड़ाणिस्तथ ज्वालामुखीन खज्ज्वाला अभेद्य सर्वसिशु शुक्रम ब्र्माणी मे रक्षे तथा अहंकार बुद्धिम बुद्धिमरक्ष मे धर्मचारिणीपनौ तथा व्यानम समानो दानमेव व यशः कीर्तिञ्च लक्ष्मीञ्च सदा रक्षतु वैष्णवी गोत्रमिन्द्राणि मे रक्षेत् पशून्मे रक्षचण्डिके पुत्रान् रक्षेन्महालक्ष्मीर्भार्यां रक्षतु भैरवी मार्गमक्षेमकरी रक्षेद्विजया सर्वतस्थिता रक्षाहीनं तु वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवि जयन्ती पापनाशिनी पदमेकन्न गच्छेत्तु यदीच्छेच्छुभमात्मनः कवचेनावृतो नित्यं यत्र यत्राधिगच्छति तत्र तत्रार्थलाभश्च तत्रा विजयः विज्चा सार्वकामिकः यं यम् कामयते कामं तं तं प्राप्नोति निश्चितम् परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः सङ्ग्रामेष्वपराजितः त्रैलोक्ये तु भवेत् कवचेनावृतः पुमान् इदं तु देव्याः कवचं देवानामपि दुर्लभम् यः पठेत् नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवीकला भवेत्तस्य त्रैलोक्येऽप्यपराजितः जीवेद्वर्षशतं साग्रम् अपमृत्युविवर्जितः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः स्थावरम जंगम वापि कृत्रिम चापि यद्विषम आभिचारा सर्वाणि मंत्रयंत्राणि भूतले भूचरा खेचरा जलजाशोपेशिका सहजा कुलजाला शाकि अंतरक्षोरा डाकि महाबला ग्रहभूतशाचाश्चंधर्वराक्षसा ब्रह्म राक्षसवेतालाः भैरवादयः नश्यन्ति दर्शनात्तस्त्य कवचे हृदि संस्थिते मानोन्नतिर्भवेऽत्राद्यस्तेजो वृद्धिकरम् परम् यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत सप्तशतीं चण्डीं कृत्वा तु कवचम् पुरा भूमण्डलं धत्ते सशैलवनकाननम् तापत्तिष्ठति मेदिन्यां सन्तदेः पुत्रपौत्रिकी देहान्ते परमं स्थानं यच्छुरैरपि दुर्लभम् प्राप्नोति पुरुषो नित्यमहामायाप्रसादतः वाराहपुराणे हरिहरब्रह्मविरचवं देव्याः कवचम् श्रीजगदम्बार्पणमस्तु